गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गजाननं भूतगणादिसेवितं कपित्तजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। सरस्वती महाभागे विद्ये कमललोचने विद्यारूपे विशालाक्षि विद्यां देहि नमोऽस्तु ते। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बा त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथासम्बोधनाबोधितं लोके सज्जनषट्पदैरहरः पेपीयमानं मुदा भूयात् भारतपङ्कजं कलिमलप्रध्वंसिनः श्रेयसे। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोः पदमवाप्नोति भयशोकविवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च। मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्भसि स्नानं संसारमलनाशनं। गीतासु गीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता। भारतामृतसर्वस्वं विष्णोर्वक्त्राद्विनिसृतं गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। एकं शास्त्रं देवकीपुत्रगीतमेको देवो देवकीपुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं
मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तु ते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि प्रारब्धं भुज्यमानो हि गीताभ्यासरतः सदा समुक्तः स सुखी लोके कर्मणा नोपलिप्यते महापापादिपापानि गीताध्ययनं करोति चेत् क्वचित् स्पर्शं न कुर्वन्ति नलिनीदलम् अम्बुवत् गीतायाः पुस्तकं यत्र यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै यत्र गीताविचारश्च पठनं पाठनं श्रुतं तत्र अहं निश्चितं पृथ्वीं निवसामि सदैव हि चिदानन्देन कृष्णेन प्रोक्ता स्वमुखतोऽर्जुन वेदत्रयी परानन्दा तत्त्वार्थज्ञानसंयुता अष्टादश जपेन्नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं स लभते ततो याति परं पदम् गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयो देहान्ते परमं पदम् मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं बर्हि पिच्छावचूडाङ्गं कृष्णं वन्दे जगद्गुरुं रुक्मिणीकेलिसंयुक्तं पीताम्बरसुशोभितम् अवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुम् उत्फुल्लपद्मपत्राक्षं नीलजीमूतसन्निभं यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुम् अस्तु इदानीं 250 श्लोकं पठनीयम् सूर्या भगिनी सूर्या भगिनी म्यूट లో ఉన్నారు మీరు 53 కదా 52 यदा ते मोहकलितं तदपि पठनीयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासु निर्वेदं श्रोतव्यस्य श्रुतस्य च पदच्छेदः यदा ते मोहकलिलं बुद्धिः व्यतितरिष्यति तदा गन्तासु निर्वेदं श्रोतव्यस्य श्रुतस्य पदपरिचयः यदा अव्ययं ते युष्मद् प्रकारान्त सर्वनाम शब्द षष्ठी एकवचनं मोहकलिलम् अकारान्त नपुंसकलिङ्गं द्वितीय एकवचनं
बुद्धिः इकारान्त स्त्रीलिङ्गं प्रथम एकवचनं यतितरिष्यति यतितरिष्यति बि वि अति उपसर्ग बि अति अति उपसर्ग तृ तृ धातु तृ परस्मैपदी कर्तरि लृट् प्रथम पुरुष एकवचनं तदा अव्ययं गन्तासि गम्यु परस्मैपदी कर्तरि लुट् मध्यम पुरुष एकवचनं निर्वेदम् अकारान्त पुल्लिंग द्वितीय एकवचनं श्रोतव्यस्य अकारान्त नपुंसकलिंग षष्ठी एकवचनं श्रुतस्य अकारान्त नपुंसकलिंग षष्ठी एकवचनं पदार्थः यदा यस्मिन् समये ते तव बुद्धिः मतिः मोहकलिलम् अविवेक कालुष्यं यतितरिष्यति अतिक्राम्यति तदा तस्मिन् समये श्रोतव्यस्य श्रवणीयस्य श्रुतस्य च निर्वेदं वैराग्यं गन्तासि गमिष्यसि अन्वयः यदा ते बुद्धिः मोहकलिलं यतितरिष्यति तदा श्रोतव्यस्य श्रुतस्य च निर्वेदं गन्तासि आकांक्षा व्यतितरिष्यति का व्यतितरिष्यति बुद्धिः व्यतितरिष्यति बुद्धिः किं व्यतितरिष्यति बुद्धिः मोहकलिलं व्यतितरिष्यति कस्य बुद्धिः मोहकलिलं व्यतितरिष्यति ते बुद्धिः मोहकलिलं व्यतितरिष्यति यदा ते बुद्धिः मोहकलिलं व्यतितरिष्यति तदा किं भवति यदा ते बुद्धिः मोहकलिलं व्यतितरिष्यति तदा गन्तासि यदा ते बुद्धिः मोहकलिलं व्यतितरिष्यति तदा कं गन्तासि यदा ते बुद्धिः मोहकलिलं व्यतितरिष्यति तदा निर्वेदं गन्तासि यदा ते बुद्धिः मोहकलिलं व्यतितरिष्यति तदा कस्य च निर्वेदं गन्तासि यदा ते बुद्धिः मोहकलिलं व्यतितरिष्यति तदा श्रोतव्यस्य श्रुतस्य च निर्वेदं गन्तासि तात्पर्यं तव बुद्धिः इदानीम् अविवेकरूपेण कालुष्येण युक्ता अस्ति तेन तव आत्मानात्मविवेकः नष्टः अस्ति यदा तव बुद्धिः तस्मात् कालुष्यात् मुक्ता भविष्यति तदा अद्यावधि श्रुतेषु इतः परं श्रवणीयेषु च कर्मफलेषु अवश्यं वैराग्यं प्राप्स्यसि माधवमतं यदा ते बुद्धिः मोहं जहाति तदा श्रोतव्यस्य च नितरां लाभः निर्वेदः तव भविष्यति व्याकरणं संधिः बुद्धिर्व्यतितरिष्यति बुद्धिः प्लस व्यतितरिष्यति विसर्ग संधि समासः मोहकलिलं मोहः एव कलिलं कर्मधारयः कृदन्तः श्रोतव्यस्य श्रु प्लस तव्यत् तस्य कर्मणि श्रुतस्य श्रु प्लस तस्य कर्मणि धन्यवादः सो अत्र अस्मिन् श्लोके क्रियापदानि कानि कति क्रियापदानि सन्ति करिष्यति गन्तासि अपि क्रियापदमस्ति व्यतितरिष्यति अपि क्रियापदमस्ति व्यतितरिष्यति इति क्रियापदस्य कर्तृपदं किम् मोहकलिलं बुद्धिः कर्तृपदं मोहकलिलं किम् कर्मपदं तो बुद्धिः मोहकलिलं व्यतितरिष्यति कस्य बुद्धिः मोहकलिलं
व्यतितरिष्यति? श्रोतव्यस्य ते श्रुतस्य ते ते बुद्धिः ते बुद्धिः मोहकलिलं व्यतितरिष्यति. अत्र ते षष्ठीविभक्ति, युष्मद् शब्दस्य षष्ठीविभक्ति, अतः तत् केवलं षष्ठीसम्बन्धः. ते पदस्य बुद्धि पदयोः षष्ठीसम्बन्धः अस्ति. अस्तु, कारकसम्बन्धं नास्ति तत्. तो यदा ते बुद्धिः मोहकलिलं व्यतितरिष्यति तदा किं भवति? तदा गन्तासि. तदा गन्तासि. अत्र गन्तासि इति द्वितीयं क्रियापदं. कर्तृपदं किं तत् क्रियापदस्य? श्रोतव्यस्य श्रुतस्य. अत्र अन्वयः एकवारं पश्यतु. यदा ते बुद्धिः मोहकलिलं व्यतितरिष्यति तदा श्रोतव्यस्य श्रुतस्य च निर्वेदं गन्तासि. सो गन्तासि अत्र मध्यमपुरुष एकवचने अस्ति. सो मध्यमपुरुष एकवचनम्, अतः कर्तृपदं त्वम् इति अध्याहृतं स्वीकरणीयम्. त्वम् अध्याहृतं स्वीकरणीयम्. अत्र कर्मपदम् अस्ति वा? सो त्वं गन्तासि. त्वं गन्तासि. त्वं किं गन्तासि? वैराग्यं गन्तासि. वैराग्यम् अत्र निर्वेदम् अस्ति श्लोके. तत् पुंलिङ्गशब्दः अस्ति, अतः त्वं कं गन्तासि? त्वं निर्वेदं गन्तासि. सो कस्य निर्वेदं गन्तासि? श्रोतव्यस्य श्रुतस्य च निर्वेदं गन्तासि. सो यदा तव बुद्धिः मोहकलिलं व्यतितरिष्यति मीन्स going past the mohakalilam. Mohakalilam is complete taken by the moham. When you are taken away by moham, you cannot see what is right and what is wrong. So when your buddhi surpasses that moham, when you are able to look beyond the desires, moham, atra maya, desire, in this sense we can take. Whenever your buddhi surpasses that mohakalilam, then you will be able to see what has been heard and what you are going to hear. So how will you see all those? Nirvedam means you will be immune to whatever you have heard before or whatever you are going to hear from here onwards. So many times our senses are the ones that make us agitated, right? Towards moham or towards good or towards bad, towards anything, our senses are the ones. So once we are able to cross that mohakalilam, once our buddhi is able to cross that mohakalilam, then we will become immune or indifferent to the senses. Here, shrotavyasya shrutasya, specifically what you have heard and what you are going to hear is mentioned. Means here why that is mentioned, because there might be many people telling you many things. So this is the right thing to do. You engage in this, you do this, you do that. So many things might have already been told or will be told in the future. So you will become immune to all that once that moham. Say for example, there will always be, if you consider kids, right? There will always be friends who will be telling them to do, come for a race, let us race on the motorcycles, or let us drink, let us smoke. Such things will be told. And when you are not clear, when your buddhi is still stuck in this moham or desire or maya, you tend to give in to what you have heard. But if you are able to cross that, then your mind will be more stable and you will be indifferent. No matter what people tell you, you will be able to think what is right and what is wrong and do only that. It need not apply only to
children. Even for us also as adults, sometimes we get influenced by what people tell. So, but when our mind is clear and we are able to surpass that, that desire or confusion, don't take it only as desire, confusion also, moha kalilam. So then we will be able to be indifferent to what we hear or what we have heard in the past. So atra vakyadvayam asti. So ekam te buddhihi moha kalilam vyatitarishyati. So yada tada. Those two sentences are joined by yada and tada. So prathama vakyam te buddhihi moha kalilam vyatitarishyati. Dvitiyam shrotavyasya shrutasya tvam shrotavyasya shrutasya cha nirvedam gandasi. So here yada tada, whenever we join sentences with yada tada, there is a particular label used to mark those two. Pratiyogi and anuyogi they call. Okay, in this relations, marking the karaka relations. Of course, these are not exactly karaka relations, but we mark them as pratiyogi and anuyogi. Pratiyogi is used for the yada part of the sentence. Yada vyatitarishyati, tada gantasi. Okay. So when the mind crosses the moha kalilam, then you will become indifferent. Tada tvam nirvedam gantasi. So here these are two new words you can simply get familiar with, pratiyogi and anuyogi. It is not important for the exam for this book, but I'm just introducing that so that in the future when you want to learn how to mark the karaka and the karaketara sambandhas as per the university style, how they mark, for that it will be useful. Otherwise, don't worry about it right now. So here we have two sentences. So anvaye asti. So yada te buddhihi moha kalilam vyatitarishyati tada shrotavyasya shrutasya cha nirvedam gantasi. Atra sandhi visarga sandhihi eva moha kalilam. Mohaha eva kalilam. Karmadharaya. So avadharana purvapada karmadharaya samasam. Shrotavyasya. Shrudhatoho tavyat pratyayam. Vibhakti. Tat kridanta padasya vibhaktihi shashti vibhakti. So tavyat and anir dvavapi karmani prayoge eva prayujyate. Ataha atra karmani iti dattamasti. Shrutasya. Shrudhatoho ktha pratyayam. Tadapi ktha pratyayamapi vayam karmani prayoge eva upyogam kurmah khalu. Ataha atrapi karmani iti dattamasti. Okay, astu. प्रश्नाः सन्ति वा एतस्मिन् श्लोके? अस्तु, नो चेत् अनन्तरं भावना भगिनी पठितुम् इच्छति वा? आं भगिनि। श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि। पदच्छेदः। श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधौ अचला बुद्धिः तदा योगम अवाप्स्यसि। पदपरिचय। श्रुति विप्रतिपन्ना आकारांत स्त्रीलिंग प्रथमा एकवचन। आकारांत स्त्रीलिंग प्रथमा एकवचन। यदा अव्ययम। स्थास्यति ष्ठा धातु परस्मैपदी कर्तरी लुट प्रथम पुरुष एकवचन। निश्चला आकारांत स्त्रीलिंग प्रथमा एकवचन। समाधौ
इकारांत पुल्लिंग सप्तमी एकवचन, अचला आकारांत स्त्रीलिंग प्रथमा आकारान्तं किञ्चित् दीर्घम् हाँ, आकारांत स्त्रीलिंग प्रथमा एकवचन, बुद्धिः इकारांत स्त्रीलिंग प्रथमा एकवचन, तदा अव्ययम, योगम अकारांत पुल्लिंग द्वितीया एकवचन, अवाप्स्यसि अव प्लस आप्लु परस्मैपदी कर्तरी लुट प्रथम पुरुष एकवचन, यदा यदा पदार्थः, यदा यदा ते तवः, श्रुति श्रुति विप्रतिपन्ना वेदे संशयम् आपन्ना, बुद्धिः धीः, समाधौ चित्तवृत्ति निरोधे, निश्चला स्थिरा, अचला कंपरहिता, स्थास्यति भविष्यति, तदा तस्मिन् काले योगम योगनिष्ठाम् अवाप्स्यसि लप्स्यसे। अन्वयः, यदा ते श्रुति विप्रतिपन्ना बुद्धिः निश्चलः समाधौ च अचला स्थास्यति तदा योगम् अवाप्स्यसि। अस्तु भगिनि। अनन्तरम् अल्लिराणि भगिनी। आं भगिनि। आकांक्षा अन्वय, यदा ते श्रुतिविप्रतिपन्ना बुद्धिः निश्चला समाधौ च अचला स्थास्यति तदा योगम् अवाप्स्यसि। आकांक्षक्रमः स्थास्यति, का स्थास्यति? बुद्धिः स्थास्यति। कीदृशी बुद्धिः स्थास्यति? श्रुतिविप्रतिपन्ना बुद्धिः स्थास्यति। श्रुतिविप्रतिपन्ना बुद्धिः कीदृशी स्थास्यति? श्रुतिविप्रतिपन्ना नमस्कारं महोदय, श्लोकं नमस्ते। नंबर एंतंడి? श्लोकं 53 129 पेज। निश्चला स्थास्यति। श्रुतिविप्रतिपन्ना बुद्धिः निश्चला पुनश्च कीदृशी स्थास्यति? श्रुतिविप्रतिपन्ना बुद्धिः निश्चला अचला स्थास्यति। श्रुतिविप्रतिपन्ना बुद्धिः निश्चला कुत्र अचला स्थास्यति? श्रुतिविप्रतिपन्ना बुद्धिः निश्चला समाधौ च अचला स्थास्यति। श्रुतिविप्रतिपन्ना कस्य बुद्धिः निश्चला समाधौ च अचला स्थास्यति? श्रुतिविप्रतिपन्ना ते बुद्धिः निश्चला समाधौ च अचला स्थास्यति। यदा श्रुतिविप्रतिपन्ना ते बुद्धिः निश्चला समाधौ च अचला स्थास्यति तदा किं भवति? यदा श्रुतिविप्रतिपन्ना ते बुद्धिः निश्चला समाधौ च अचला स्थास्यति तदा अवाप्स्यसि। यदा श्रुतिविप्रतिपन्ना ते बुद्धिः निश्चला समाधौ च अचला स्थास्यति तदा किम् अवाप्स्यति? यदि श्रुतिविप्रतिपन्ना ते बुद्धिः निश्चला समाधौ च अचला स्थास्यति तदा योगम् अवाप्स्यसि। तात्पर्यम्, अनेक विधानां मतानां श्रवणेन तव बुद्धिः विचलिता स्यात्। सा यदा स्थिरीभूता भविष्यति, कामवर्जिता च भविष्यति तदा समत्वरूपं योगम् अवाप्स्यसि। माध्वमतं पूर्वं श्रुतिभिः विरुद्धा सती बुद्धिः यदा वेदार्थानुकूलेन तत्त्वनिश्चयेन निश्चला भवति तदा उपायसिद्धः भविष्यसि। व्याकरणं संधिः समाधावचला समाधौ अचला संधिः बुद्धिस्तदा बुद्धिः तदा विसर्गसका समासः श्रुतिविप्रतिपन्ना श्रुतौ विप्रतिपन्ना सप्तमी तत्पुरुषः समासः अचला न चला नै तत्पुरुषः कृदन्तः विप्रतिपन्ना विप्रतिपद्ता कर्तरि। अत्र क्रियापदं किं भगिनि? హలో మహోదయ, स्थास्यति। సారీ మ్యూట్ లో వెళ్ళిపోయింది నాదే. పర్లేదు, చింతా మాస్తు భగిని. स्थास्यति अवाप्स्यसि द्वौ क्रियापदौ। सो स्थास्यति अत्र क्रिया कर्तृपदं किं? बुद्धिः स्थास्यति। बुद्धिः स्थास्यति। सो कीदृशी बुद्धिः?
Shruti vipratipanna buddhihi sthasyati. So Shruti Vipratipanna kim bhavati? Nishala bhavati. Karaka, Karaketa, Ah, Sambandhanama. Visheshanam. Buddhi Padasya Buddhi Visheshanam. padasya visheshanam Shruti vipratipanna. Shruti Vipratipanna. Uttamam. Anantaram, Buddhihi, Shruti Vipratipanna Buddhihi, Katham Sthasyati or Kidrishi Sthasyati. Nishala sthasyati. Punaha Kidrishi Punaha achala sthasyati. Sthasyati. Sthasyati ityukte bhavishyati. So buddhihi Shruti Vipratipanna buddhihi nischala achala bhavishyati or sthasyati. Atra sthasyati asti. Kintu artham bhavishyati autundi. Atra nischala achala ete kim bhavishyati sambandhanama. Visheshanam Shruti vipratipanna buddhihi visheshanani. Buddhi padasya videya visheshanam bhavishyati. Videya visheshanani. साधारण विशेषणं नास्ति विधेय विशेषणं भविष्यति अस्तु अनन्तरं कुत्र कुत्र अचला स्थास्यति समाधौ अचला स्थास्यति समाधौ अतः समाधौ इति किं भविष्यति कारकसम्बन्धे अधिकरणकारकसम्बन्धे अधिकरणम् उत्तमं सो समाधौ श्रुतिविप्रतिपन्ना बुद्धिः निश्चला अचला समाधौ निश्चला अचला स्थास्यति कस्य बुद्धिः ते बुद्धिः अत्र ते अर्थं तव योर बुद्धिः अत्र ते केवलं षष्ठीसम्बन्धः एव बुद्धिपदस्य षष्ठीसम्बन्धमेव अस्ति सो यदा श्रुतिविप्रतिपन्ना ते बुद्धिः निश्चला अचला समाधौ अचला स्थास्यति तदा किं भवति तदा अवाप्स्यसि अत्र कर्तृपदं किम् अवाप्स्यसि योगम् अवाप्स्यसि योगं किं भविष्यति कारकसम्बन्धे कर्तृपदं वा कर्मपदं वा कर्मपदं कर्तृपदं किं भविष्यति त्वम् अध्याहृतं स्वीकरणीयम् अत्र श्लोके नास्ति सो त्वं योगम् अवाप्स्यसि तदा त्वं योगम् अवाप्स्यसि when your mind shruti vipratipanna mind means your mind which is confused by what is given in the Vedas संशयात्मका आत्मा samshayam correct so by making it calm like nischala achala samadhau nischala achala sthasyati chet tada tvam yogam avapsyasi so when your mind which is in confusion is able to become through meditation samadhau means by meditation in meditation or through meditation when it becomes nischala and achala unwavering okay then you will be able to obtain yoga nishtham lapsyase so shruti vipratipanna we discussed this even last week so basically here one thing I was not sure if I used the correct words last week so we discussed that Brahma Jnanam surpasses what is given in the Vedas, right? So when we were discussing that shloka where whatever we are able to do with the water in a well, we will be able to do with the water in a bigger water body, like a lake or something. Similarly, a person with the knowledge of the Vedas, whatever he is able to do, a person who is a Brahma Jnani, his knowledge will surpass that. So rather than saying that the knowledge surpasses, I think it is better if we put it like this. Whatever is given in the Vedas, we have to see the inner meaning of it. So at the surface level,
like how I said, the phalastuti of the stotras. That is the surface level understanding. If you are only going to take the word to word meaning of what is given there, these are all given in the Vedas. So in Vedas, such things, many such things are given. How to obtain Swargam, how to obtain Punyam, all these are given. But we have to look beyond that. Those all are whatever is given is fine. It is true, and but we have to see beyond that. He who is able to see beyond the superficial meaning of what is given in the Vedas, so he is called Brahmajnani. So that is what was discussed in that shloka. Okay, so here we should not stop at what is given. So this is how you obtain Swargam. We should not stop there. We have to look into further into what does it mean. So we have to see beyond what is given. That is Brahmajnanam. So I just wanted to make sure. So here this Shruti Vipratipanna, Vede Samshayam Apanna. So that confusion, many people think, okay, this is what is given. So this is what is going to happen. So if I read this stotram for 3 times, then I am going to get this. That is where they will stop. But that is not where one should stop. One should go beyond that. I will give you another small example. Say, for example, many people say that Aditya Hridayam, right? If you chant that, if you chant the Aditya Hridayam, you will be blessed with good health, and whatever health issues that you have will be removed. So that is what is given in the Vedas. Say, okay? But actually the meaning beyond that, what we have to see and understand is, we have to actually get out and look at the sun, spend time in the sun. Of course, Aditya Hridayam describes about, the sun and how the benefits of it, and even the description of the sun and how the colors change and all that. There is so much described there. But by simply sitting inside the house and chanting that stotra, some benefit will be there, definitely, because simply by chanting any stotra, you will benefit. But that is not enough. You have to actually get out of your house, look at the sun, pray to him, spend some time in the sun, make sure that the rays are absorbed by your body. That is when your system will be actually cleansed, and that is when your health will actually improve. That is what needs to be understood. So when somebody thinks just by chanting Aditya Hridayam, everything will be fine, that is confusion. That is superficial knowledge. But once you look beyond that and understand that exposure to the sun, of course, during the safe timing of the sun rays, then the health will actually improve and you will actually benefit. That is the reason why our rishis had this ritual of doing the Surya Namaskara in the morning, offering the water, to Surya in the morning times and in the evening times. Why they picked only those 2 timings is that is when the sun's rays are not very harmful. Of course, they do it in the afternoons also, but mostly this. And why that water is being offered in your hands, and you will be looking at the water. When you are holding water in your hands in that angle, it will act like a prism. The water in your hand will act like a prism. It will take a shape of a prism. So the sun's rays will fall there, and when you are looking at that, those rays will enter your eyes, and it is good. Sun gazing, they call it, and it is very good. It will help with your health a lot. So you can directly look at the sun, or sometimes even this practice is observed. Both are there, but you have to do that only in the safe period, like 1 hour within the sunrise and 1 hour just before the sunset. Both these timings are safe to look at the sun directly with your naked eye. So that will actually benefit a lot more coming to the health point of view, and simply spending time in the sun also. That way, your body will absorb the sun's rays and all the good, and there are so many benefits. That is a whole different thing. What I'm saying is, just by chanting Aditya Hridayam will definitely benefit to some extent, but to completely get the benefit,
we have to look beyond that and, do all this. So similarly for everything, even reading Bhagavad Gita shlokas, just by reading the shlokas, we won't get anything, right? Of course, just by chanting itself, our mind will calm down and it will benefit to some extent. But if we understand what is given in the shlokas and try to practice even at least one point, and slowly transform ourselves into, how a person should lead the life based on what is given here, then that is the actual benefit. That is Brahmajnanam. If we are able to understand that and try to put it into practice, then we are going in that path further. But if we stop only with the chanting, there will be some benefit, but we are not completely benefiting by whatever is given. So that I just wanted to make clear. It's not that what is given in the Vedas is incorrect or anything. It is correct, but there is so much more. It is if we just look at the superficial part of what is given, it is not sufficient. That is where this Shruti Vipratipanna. How can somebody be confused with what is given in the Vedas? Or how can we compare that it is less than Brahmajnanam? It is because of how much we are able to absorb and understand. So that I just wanted to make clear, whatever we discussed even in the last class. Okay. So it is not like it is not enough what is given in the Vedas. It is everything is there, but how we understand and how we take it to the next level is what is called the Brahmajnanam. That is the Tattvam, understanding the Tattvam. Because we say again that like Paramatma is everywhere, Prakriti and Purusha. But then we are also asked to leave, to not be attached to this Prakriti. So why? So such things. So understanding beyond what is there is Brahmajnanam. That we have to slowly try and practice. That is when our buddhi will become more clear, achala and nischala. And then we will obtain yoga. Astu. So here also we have two sentences. Yada te shruti vipratipanna buddhihi nischala samadhau cha achala sthasyati tada yogam avapsyasi. Astu. Anantaram sandhi vishaye yantavanta desha sandhihi. Anantaram visarga sandhi. Shruti vipratipanna. Shrutau vipratipanna. Saptami tatpurusha. Achala. Na chala nai tatpurusha. Vipratipanna. Pad dhatoho ktha pratyayam viprati. Upasargaha. Any questions in this shloka? Astu. Anantaram Tirumala Bhagini patitum ichchati va? Astu. Alivelu Bhagini? आं भगिनी नमस्कारः। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधीः किं प्रभाषेत किमासीत व्रजेत किं। पदच्छेदः। अर्जुनः उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधीः किं प्रभाषेत किम् आसीत व्रजेत किम्। पदपरिचयः। स्थितप्रज्ञस्य मकारान्त पुंलिङ्ग षष्ठी विभक्ति एकवचनं। का किं शब्दस्य मकारान्त सर्वनाम स्त्रीलिङ्ग प्रथमा विभक्ति एकवचनं। भाषा आकारान्त स्त्रीलिङ्ग प्रथमा विभक्ति एकवचनं। समाधिस्थस्य अकारान्त पुंलिङ्ग षष्ठी विभक्ति एकवचनं। केशव अकारान्त पुंलिङ्ग संबोधना एकवचनं। स्थितधीः ईकारान्त पुंलिङ्ग प्रथमा एकवचनं। किं मकारान्त सर्वनाम शब्द नपुंसकलिङ्ग प्रथमा एकवचनं। प्रभाषेत प्र उपसर्ग भाष धातुः आत्मनेपदी विधिलिङ्ग लकारं प्रथम पुरुष एकवचनं। किं किं शब्दस्य मकारान्त सर्वनाम नपुंसकलिङ्ग प्रथमा विभक्ति एकवचनं। आसीत आस् धातोः आत्मनेपदी विधिलिङ्ग लकारं प्रथम पुरुष एकवचनं।
व्रजेत व्रज धातोः आत्मनेपदी विधिलिङ्गलकार प्रथमपुरुष एकवचनं पदार्थः केशव कृष्ण समाधिस्थस्य योगनिष्ठस्य स्थितप्रज्ञस्य दृढबुद्धेः का भाषा किं लक्षणं स्थितधीः दृढबुद्धिः किं किं प्रभाषेत वदेत् किं कथम् आसीत उपविशेत् किं कुत्र व्रजेत् गच्छेत् अन्वयः केशव समाधिस्थस्य स्थितप्रज्ञस्य का भाषा स्थितधीः किं प्रभाषेत किम् आसीत किं व्रजेत आकाङ्क्षा अपि पठामि भगिनि आं भगिनि पठतु अस्तु आकाङ्क्षा भाषा कस्य भाषा स्थितप्रज्ञस्य भाषा स्थितप्रज्ञस्य कीदृशस्य भाषा स्थितप्रज्ञस्य समाधिस्थस्य भाषा स्थितप्रज्ञस्य समाधिस्थस्य भाषा सा स्थितप्रज्ञस्य समाधिस्थस्य भाषा का किञ्च सः स्थितधीः बहिर्मुखः चेत् तत् भाषेत तत् आसीत तत् व्रजेत किञ्च सः स्थितधीः बहिर्मुखः चेत् किं भाषेत किम् आसीत किं व्रजेत श्लोके सम्बोधनापदं किं केशव तात्पर्यं केशव यः एकाग्रतावान् भवति तस्य व्यवहारः कीदृशः भवति भगिनी यू आर् आन् म्यूट् भगिनी एकनिमिषम् श्लोके सम्बोधनापदं किं केशव तात्पर्यं केशव यः एकाग्रतावान् भवति तस्य व्यवहारः कीदृशः भवति सोऽयं स्थितप्रज्ञः यदा बहिर्मुखः भवति तदा कथं भाषणं करोति कथं सः उपविशति कथं गच्छति स्थितप्रज्ञस्य लक्षणानि कानि व्याकरणं समासः स्थितप्रज्ञस्य स्थिता प्रज्ञा यस्य सः तस्य बहुव्रीहिः समाधिस्तस्य समाधौ स्थितः तस्य सप्तमी तत्पुरुषः स्थितधीः स्थिताधीः यस्य सः बहुव्रीहिः धन्यवादः भगिनी धन्यवादः सो अत्र क्रियापदं किम् प्रभाषेत व्रजेत आसीत समाधिस्थस्य स्थितप्रज्ञस्य का भाषा स्थितधीः किं प्रभाषेत किम् आसीत किं व्रजेत सो आसीत प्रभाषेत व्रजेत का भाषा अस्ति अत्र अस्ति अध्याहृतं स्वीकरणीयम् अस्ति अपि क्रियापदम् ओके सो चत्वारः सन्ति सो व्रजेत स्थितधीः किं व्रजेत स्थितधीः अत्र अध्याहृतं स्वीकरणीयं प्रथमवाक्ये अस्ति स्थितधीः किं प्रभाषेत अत्र अस्ति किन्तु किमासीत किं व्रजेत तदपि तत्रापि स्थितधीः उद्देश्य एव सो कर्तृपदं किं भविष्यति स्थितधीः स्थितधीः कर्तृपदं प्रभाषेत क्रियापदं किं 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 भविष्यति how does he speak how does he behave so kim atra kriya visheshanam okay how does he conduct himself how does he sit how does he go how does he speak so how atra kim padam asti kintu katham tatsya अर्थः कथं कथं व्रजेत कथम् आसीत कथं प्रभाषेत इति अतः क्रियाविशेषणं सो प्रभाषेत क्रियापदं स्थितधीः कर्तृपदं किम् इति क्रियाविशेषणम् अस्ति पुनः किम् आसीत सो स्थितधीः किम् आसीत पुनः आसीत क्रियापदं स्थितधीः कर्तृपदं किं क्रियाविशेषणं स्थितधीः किं व्रजेत व्रजेत क्रियापदं स्थितधीः कर्तृपदं किं क्रियाविशेषणं
समाधिस्थस्य स्थितप्रज्ञस्य का भाषा? समाधिस्थस्य स्थितप्रज्ञस्य का भाषा अस्ति? सो भाषा का भाषा अस्ति? अत्र का कर्तृपदं स्वीकरणीयं. भाषा विधेयविशेषणं भवति. स्थितप्रज्ञस्य इति षष्ठीसम्बन्ध का पदस्य, समाधिस्थस्य इति विशेषणं. स्थितप्रज्ञस्य पदस्य विशेषणं समाधिस्थस्य. सो का भाषा अस्ति? का क्रियापदं, भाषा विधेयविशेषणम्. अस्तु. अस्ति अध्याहृतं क्रियापदं, केशव संबोधनपदम्. अनन्तरं समासं. स्थितप्रज्ञस्य, स्थिता प्रज्ञा यस्य सः, बहुव्रीहिः. समासपदस्य विभक्तिः तस्य, षष्ठी विभक्ति. समाधिस्तस्य, समाधौ स्थितः. So he who is in samadhi. Sthita prajna yasya saha, he who has a sthita prajna. Okay, that is bahuvrihi, and this is saptami tatpurusha. Sthita dhihi yasya saha, he who has a stable mind, bahuvrihi. He who has a stable knowledge, sthita prajna. He who is in yoga or in that nischala state, samadhau sthitaha, saptami tatpurusha. So sthitaha itself is indicating a person. So he who is in samadhi. So samadhau sthitaha, saptami tatpurusha. Any questions in this shloka? Astu. Anantaram Murti Mahodaya. पठितुमिच्छति वा? मूर्ति महोदय. ओके. जयप्रद गारु. नमस्ते. नमस्ते. अहं पठितुं न शक्नोमि. अस्तु महोदय, चिन्ता मास्तु. प्रजहाति यथा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते. पदच्छेदः. प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मनि एव आत्मना तुष्टः स्थितप्रज्ञः तदा उच्यते. पदपरिचयः. पदं प्रजहाति प्रा प्लस वो हाक परस्मैपदी कर्तरी लट् लकार प्रथम पुरुष एकवचन. कामान् अकारांत पुल्लिंग द्वितीय बहुवचन. पार्थ अकारांत पुल्लिंग संबोधन एकवचन. आत्मनि आत्मन न प्रत्यय नकारांत पुल्लिंग सप्तमी एकवचन. तुष्टः अकारांत पुल्लिंग प्रथमा एकवचन. तदा अव्ययम्. यदा अव्ययम्. सर्वान् अकारांत सर्वनाम कदमी कदा सर्वनाम शब्द पुल्लिंग द्वितीय बहुवचनम्. मनोगतान् अकारांत पुल्लिंग द्वितीय बहुवचनम्. आत्मना आत्मन नकारांत पुल्लिंग तृतीय एकवचनम्. स्थितप्रज्ञः अकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम्. उच्यते वच् परस्मैपदी कर्मणि लट् लकार प्रथम पुरुष एकवचनम्. पदार्थः पार्थ धनंजय यदा यस्मिन् समये
मनोगतान् चित्तसन्निहितान् सर्वान् सकलान् कामान् अभिलाषान् प्रजहाति परित्यजति तदा तस्मिन् समये आत्मना एव स्वेन एव आत्मनि स्वस्मिन् दृष्टः स्थितप्रज्ञः उच्यते कथ्यते। अन्वयः पार्थ यदा सर्वान् कामान् मनोगतान् प्रजहाति आत्मना एव आत्मनि तुष्टः तदा स्थितप्रज्ञः उच्यते। आकांक्षा చదవమంటారా? प्रजहाति कान् प्रजहाति कामान् प्रजहाति कति कामान् प्रजहाति सर्वान् कामान् प्रजहाति सर्वान् कामान् कीदृशान् प्रजहाति सर्वान् कामान् मनोगतान् प्रजहाति सर्वान् कामान् मनोगतान् कीदृशः प्रजहाति सर्वान् कामान् मनोगतान् तुष्टः प्रजहाति सर्वान् कामान् मनोगतान् केन तुष्टः प्रजहाति सर्वान् कामान् मनोगतान् आत्मना तुष्टः प्रजहाति सर्वान् कामान् मनोगतान् आत्मना कुत्र तुष्टः प्रजहाति सर्वान् कामान् मनोगतान् आत्मना आत्मनि तुष्टः प्रजहाति यदा सर्वान् कामान् मनोगतान् आत्मना आत्मनि तुष्टः प्रजहाति तदा कीदृशः उच्यते यदा सर्वान् कामान् मनोगतान् आत्मना आत्मनि तुष्टः प्रजहाति तथा स्थितप्रज्ञः उच्यते। श्लोके संबोधनपदं किं केशव? तात्पर्यं पार्थ यदा मनसि प्रविष्टान् सर्वान् अपि इच्छाभेदान् परित्यजति यदा च निरपेक्षः सन् परमार्थ दर्शनात् अन्यस्मिन् सर्वस्मिन् अपि विषये अनासक्तः भवति तदा आत्मना आत्मनि एव तुष्टः भवति सः एष स्थितप्रज्ञः इति उच्यते। माध्वमतं मनोगतान् अरिषड्वर्गान् यदा प्रजहाति यदा च परमात्मनः प्रसादेन आत्मानं सन्तुष्टः मन्यते तदा सः स्थितप्रज्ञः इत्युच्यते। व्याकरणं संधिः आत्मन्येव आत्मनि प्लस एव एण् संधिः आत्मन्येवात्मना आत्मन्येव प्लस आत्मना सवर्णदीर्घ संधिः स्थितप्रज्ञः प्लस तदा विसर्ग संधिः सकारः तदोच्यते तदा प्लस उच्यते गुणसंधिः समासः मनोगतान् मनः गतः तान् द्वितीय तत्पुरुषः स्थितप्रज्ञः दृश्यताम् सेकंड अध्यायं 54 श्लोक कृतन्तः गतान् दृश्यतां सेकंड अध्यायं 24 श्लोक तुष्टः तुष् प्लस कर्तरि। धन्यवादः। अस्तु अत्र एकं निमिषम् क्रियापदं किं? प्रजहाति प्रजहाति एव क्रियापदं वा द्वितीयमपि अस्ति? उच्यते तदपि अस्ति। सो क्रियापदद्वयम् अस्ति। सो प्रजहाति अत्र कर्तृपदं किम्? सर्वान् हरि ओं भगिनी पुटसंख्या किं भगिनी क्षम्यताम् 131 धन्यवादः।
अत्र यदा सर्वान् कामान् मनोगतान् प्रजहाति आत्मना एव आत्मनि तुष्टः तदा स्थितप्रज्ञः उच्यते. So अत्र अत्र कथं भवितुमर्हति? आत्मना केशव सम्बोधनपदं రాంగేమో కదండి ఇక్కడ. పార్థ కేశవ ఎక్కడుంది? ఓహో, సంబోధన పదం. ఆకాంక్షల కింద ఉంది కదా. ఆమామాం, కేశవ నాస్తి, పార్థ సంబోధన పదం. సో అత్ర ఆత్మనా ఆత్మని తుష్టః సర్వాన్ మనోగతాన్ కామాన్ యదా ప్రజహాతి తదా సహ స్థితప్రజ్ఞః इति उच्यते. तथा वक्तुं शक्यते. सो तुष्टः प्रजहाति, अत्र तुष्टः अपि अस्ति. अन्वयम् एकवारं पश्यतु. यदा सर्वान् कामान् मनोगतान् प्रजहाति आत्मना एव आत्मनि तुष्टः तदा स्थितप्रज्ञः उच्यते. सो तुष्टः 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 इत्युक्ते he who is happy. तुष्टः तुष्टः सर्वान् कामान् मनोगतान् प्रजहाति. तुष्टः कथं तुष्टः भवति? सः आत्मना एव आत्मनि तुष्टः. So he who is happy within himself or within by whatever he has. And how does he make himself happy? By himself. Atmana eva. Atmana atmani eva tushtaha. So he who is happy with his self, with whatever he has. Saha tushtaha, that person who is happy, sarvan manogatan kaman prajahati. He will be able to leave prajahati, tyajati. He will be able to leave all the desires because he is happy within himself. So he will be easily be able to leave all the desires or ichha, prajahati. Yada, when that happens, when a person who is happy within himself is able to leave all the desires, yada tat bhavati tada sthitaprajnah iti uchyate. That kind of person is called sthitaprajnah. So he who is happy by himself and he is making happy by himself, within himself he is happy and he is making himself happy by self. So atmana atmani tushtaha. Such kind of person will be able to leave all the desires, and when he is able to do that, that person is called sthitaprajnah. Yada atmana atmani tushtaha naraha or tushtaha kaman sarvan manogatan kaman prajahati tada sthitaprajnah uchyate. So here, to make it more easy for the anvaya, you can saha sthitaprajnah iti uchyate. Like that you can add a few words to make the anvaya more clear. Okay? Saha sthitaprajnah iti uchyate. యహ సహ పెట్టచ్చు కదండి. యహ సర్వాన్ కామాన్ మనోగతాన్ ఆత్మన ఆత్మని తుష్టః ప్రజహాతి సహ స్థితప్రజ్ఞః ఉచ్యతే. अत्र श्लोके यदा दत्तमस्ति खलु तदा उच्यते. यदा तदा श्लोके एव अस्ति. अतः तत् तानि पदानि उपयोगं करणीयं. यदा तदा we have to use because they are given in the shloka. But in addition, tada saha sthitaprajnah iti uchyate. That we can add to make the sentence more complete. But otherwise, yada tada is already there in the shloka, so we cannot leave it. So when a person is happy within himself and he is able to overcome or leave his desires, sarvan manogatan kaman. Manogatan is chitta sannihitan, means close to his mind.
So whatever desires are close to his mind, such kind of desires, if he is able to leave, when he is able to leave, then he is called Sthita Prajnaha. When a person becomes happy within himself and is able to leave all the desires, then he is called Sthita Prajnaha. Normally, in the regular context, what you said is fine. Yaha naraha or yaha tushtaha sarvan manogatan kaman prajahati saha sthita prajnaha bhavishyati. Tadapi vaktum shakyate in normal language. But since we are doing the analysis of the shloka, and in the shloka we have the yada and tada, we have to use those words. So atra tatparyam yada manasi pravishtan sarvan api ichha bhedan parityajati yada cha nirapekshaha san paramartha darshanat anyasmin sarvasmin api vishaye anasaktah bhavati tada atmana atmani eva tushtah bhavati. Saha yeshah sthitaprajnah iti uchyate. Manogatan arishadvargan yada prajahati yada cha paramatmanah prasadena atmanam santushtam manyate tada saha sthitaprajnah ityuchyate. So here arishadvargan, he who overcomes the arishad vargas. So the 6 enemies, kama, krodha, lobha, moha, matsarya. He who is able to overcome all that, which are close to our mind, they are always there, right? That desire, that lobha, that krodha, they are very closely connected to our mind. But when we are able to leave those, then and punah yada cha paramatmanah prasadena atmanam santushtam manyate. So whatever is given to us by the Paramatma, this Atma, okay, this body or this Atma, the Jivatma, if we are happy with that, tada saha sthita prajnaha ityuchyate. And we have to use this to make ourselves happy within ourselves, with whatever we have, in that sense. Astu. Anantaram, sandhi, yand sandhi, savarna dirgha sandhi, visarga sandhi, guna sandhi. Manogatan samasaha, manaha gataha tan, dvitiya tatpurusha. Means wherever the mind goes, if we go, that is called manogatan. Means we are closely, whatever the mind says, we are following that. Sthita prajnaha. So sthita prajnaha purvatana shloke eva asti sthita prajna yasya saha. Sthita prajnaha. Gatan kridanta. So gatan gam dhatoho ktha pratyayam. Tushtaha tush dhatoho ktha pratyayam. Astu. Any questions in this shloka? Astu. Atam Bhagin, Putha Sankhya Kaha, I'm sorry, I 131 Bhagini. 131? Dhanyavad. So Sri Lakshmi Bhagini patitum ichchati va? आं भगिनि दुःखेष्वनुद्विग्नमना सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते पदच्छेदः दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीः मुनिः उच्यते पदपरिचयः दुःखेषु अकारान्तः नपुंसकलिङ्गः सप्तमी बहुवचनं सुखेषु अकारान्तः नपुंसकलिङ्गः सप्तमी बहुवचनं वीतरागभयक्रोधः अकारान्तः पुल्लिङ्गः प्रथमा एकवचनं मुनिः इकारान्तः पुल्लिङ्गः प्रथमा एकवचनं अनुद्विग्नमनाः अनुद्विग्नमनस् सकारान्तः पुल्लिङ्गः प्रथमा एकवचनं विगतस्पृहः
अकारान्तः पुल्लिङ्गः प्रथमा एकवचनं स्थितधीः ईकारान्तः पुल्लिङ्गः प्रथमा एकवचनम् ईकारान्तः अपि पुल्लिङ्गः अस्ति वा भगिनि आम् बहु विरलः खलु आम् भगिनि उच्यते वच् परस्मैपदी कर्मणि लट्लकारे प्रथमपुरुषे एकवचनं पदार्थः दुःखेषु आपत्सु अनुद्विग्नमनाः उद्वेगशून्यचित्तः सुखेषु सम्पत्सु विगतस्पृहः नष्टाभिलाषः वीतरागभयक्रोधः रागद्वेषभयरहितः मुनिः मौनी स्थितधीः दृढबुद्धिः उच्यते कथ्यते अन्वयः दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः मुनिः स्थितधीः उच्यते आकांक्षा उच्यते इति क्रियापदं कः उच्यते स्थितधीः उच्यते कीदृशः स्थितधीः उच्यते मुनिः स्थितधीः उच्यते कीदृशः मुनिः स्थितधीः उच्यते अनुद्विग्नमनाः मुनिः स्थितधीः उच्यते केषु अनुद्विग्नमनाः मुनिः स्थितधीः उच्यते दुःखेषु अनुद्विग्नमनाः मुनिः स्थितधीः उच्यते दुःखेषु अनुद्विग्नमनाः पुनश्च कीदृशः मुनिः स्थितधीः उच्यते दुःखेषु अनुद्विग्नमनाः विगतस्पृहः मुनिः स्थितधीः उच्यते दुःखेषु अनुद्विग्नमनाः केषु विगतस्पृहः मुनिः स्थितधीः उच्यते दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः मुनिः स्थितधीः उच्यते दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः पुनश्च कीदृशः मुनिः स्थितधीः उच्यते दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः मुनिः स्थितधीः उच्यते तात्पर्यं स्थितप्रज्ञस्य मनः दुःखेषु अनुद्विग्नं भवति सः सुखेषु स्पृहावान् न भवति रागात् भयात् क्रोधात् च सः अतीतः भवति व्याकरणं सन्धिः दुःखेष्वनुद्विग्नमनाः दुःखेषु प्लस अनुद्विग्नमनाः यणसन्धि स्थितधीर्मुनिरुच्यते स्थितधीः प्लस मुनिः स्थितधीर्मुनिः विसर्गसन्धि रेफः स्थितधीर्मुनिः प्लस उच्यते विसर्गसन्धिः रेफः समासः अनुद्विग्नमनाः अनुद्विग्नं मनः यस्य सः बहुव्रीहि समासः विगतस्पृहः विगता स्पृहा यस्मात् सः बहुव्रीहि समासः वीतरागभयक्रोधः रागः भयं क्रोधः च रागभयक्रोधाः द्वन्द्वसमासः वीताः रागभयक्रोधाः यस्मात् सः बहुव्रीहि समासः स्थितधीः दृश्यताम् द्वितीय अध्याये चतुष्पञ्चाशत् वा चतुष्पञ्चाशत् श्लोकः कृदन्तः विगतः वि प्लस गमुल् प्लस त प्रत्ययः कर्तरि तो स्थिता धीः यस्य सः स्थितधीः बहुव्रीहि समासः स्थिताधीः न लिखितम् अस्ति भगिनि स्थितधीः एव लिखितम् अस्ति अहं विग्रहवाक्यम् उक्तवती स्थिता धीः यस्य सः अस्तु अस्तु he who has a stable mind धन्यवादः भगिनि अत्र क्रियापदं किम् उच्यते उच्यते एकमेव अस्ति वा एकमेव अस्ति एकमेव उच्यते इति कर्मणि प्रयोगे अस्ति सो कर्तृपदं किम् अत्र दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः कर्मणि इत्यर्थे प्रथमा ये प्रथमा विभक्तौ पदानि सन्ति ते एव कर्तृपदम् इति अहं मन्ये कर्मपदं खलु कर्मपदं प्रथमा विभक्ति पदानि कर्मपदानि
So आम् atra kartrupadam na dattamasti. आम् आम् Chinta mastu. Karmani prayoge kartrupadam nasti chetapi chinta nasti. Karmapadam kim? मुनिः अनुद्विग्नमनाः Munihi. विगतस्पृहः Ekam स्थितधीः nimisham. Anutvignamanah iti prathamam karmapadam munihi. Munihi iti मुनिः एतत् सर्वे विशेषणानि इति अहं मन्ये अनुद्विग्नमनाः विशेषणमस्ति मुनिः एतत् पदस्य विशेषणमस्ति स्थितधीः मुनिः स्थितधीः उच्यते that kind of muni, a person who is mauni is called sthitadhihi. So sthitadhihi vidheya visheshanam. विधेयविशेषणं तु मुनिः अस्तु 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 अनुद्विग्नमनाः विशेषणं तु मुनि. कथं भगिनि स्थितधीः अनुद्विग्नमनाः इति नास्ति वा Because sthitadhihi is videya visheshana to muni, you cannot mark anudvigna manaha as visheshana to sthitadhihi. The actual karma padam is munihi. So we have to say that anudvigna manaha is visheshana to munihi only. Astu. And anantaram punaha पुनः विगतस्पृहः अपि विगतस्पृहः अपि मुनिः अपरं विशेषणम् अपरं विशेषणं अनन्तरं वीतरागभयक्रोधः तदपि विशेषणमेव मुनि शब्दस्य विशेषणमेव आम् दुःखेषु आधारे अधिकरणमेव तो कस्य पदस्य अधिकरणं विषयाधिकरणं वा विषयाधिकरणमेव बट लिंक्ड टू विच वर्ड विच क्रियापदम् अनुद्विग्नमनाः you have to connect दुःखेषु to अनुद्विग्नमनाः as अधिकरणं तथा एव सुखेषु विगतस्पृहः सुखेषु is अधिकरणं to विगतस्पृहः अनन्तरं वीतरागभयक्रोधः अत्र अधिकरणं नास्ति ओके सो दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः मुनिः स्थितधीः उच्यते okay a person who is in the dukkha anudvigna manaha he is not disturbed in the sukha vigatasprihah he is not excited vitaraga bhaya krodha he does not have the emotions of raga bhaya and krodha that kind of muni okay is called sthitatihi अस्तु भगिनि धन्यवादः अनन्तरं समासे अनुद्विग्नमनाः अनुद्विग्नं मनः यस्य सः उद्वेगशून्य चित्तः अनुद्विग्नं means उद्वेगशून्यं so a mind which is unperturbed which is not disturbed he is called अनुद्विग्नमनाः विगतस्पृहः विगता स्पृहा यस्मात् सः स्पृहा इत्युक्ते डिजायर अपि अभिलाषा और इच्छा तदपि अर्थमस्ति अतः विगता स्पृहा यस्मात् सः he who has no desire or from whom the desire is gone तदपि बहुव्रीहि वीतरागभयक्रोधः रागः भयं क्रोधः च रागभयक्रोधाः तत् इतरेतरद्वन्द्वः वीताः रागभयक्रोधाः यस्मात् सः from whom all the raga bhaya krodha are gone that is also bahuvrihi vigatah is kta pratyayanta of gam dhatu and vi upasarga sthitadhihi yasya saha he whose mind is stable
Astu. Anantaram, any questions in this shloka? Madam, I got a small doubt. Ah. This Chitadihi Munihi Uchate, the other ones are only Kriya Padas to no, Visheshnas to either direct Visheshna or Vijay Visheshna to Chitadihi. Karma is not there. So is it Bhave Vakya? No, no, no. Uchate is there. No, Uchate is it is telling it is passive voice. So महोदय no karma is there. कर्मपदानि सन्ति Karmapadam. कर्तृपदानि नास्ति कर्तृपदानि नास्ति अत्र Chitadihi Uchate. No, Munihi Uchate. न महोदय कर्मणि कर्मणि Karma is not there. No, karma is not कर्मणि there. प्रयोगे कर्म प्रथमा एव खलु प्रथमा विभक्तौ एव खलु भवन्ति Karma is not karma. Okay, karma asti. This is karmani prayogam asti. Ataha, see, uchyate is vach dhatu. Okay. It is the sakarmaka kriyapadam, sakarmaka dhatu. Okay. So it is in karmani prayoga. Uchyate is in karmani prayoga. So Karma karmapadam, munihi is karmapadam to uchyate. Karta. Karta atra asti. Karta is not there. Oh, in this sloka, karta is not there. Okay. See, uchyate is in prathama vibhakti ekavachana. Okay. Not prathama vibhakti. I meant prathama purusha ekavachana. Kintu it will follow the karma padam. So the kartrapadam you can take anything. You can take in ekavachana or bahuvachana. Janaihi, you can say. Janaihi uchyate. It is said by the people. What is said by the people? That a person who is stable or unperturbed during difficult times, who is not excited, with in happy times, and who is immune to all the emotions. Such kind of muni is called sthitadhihi. Janaihi. Janaihi uchyate. That kartrapadam you can take anything. But it is not required to take, because this is a karmani prayoga vakya. Kartrapadam vikalpena eva bhavati. Ataha adhyahritameva na swikaraniyam. Not necessary. In a kartari prayoga, if the kartrapadam is not given, it is better if we take adhyahritam, because it is a kartari prayoga and karta needs to be there. Though it is implied by the kriyapadam, in Anvaya Rachana, to make it more clear, we add as adhyahritam. Okay, that way karta is this munihi. No. Karta is not muni. That's Karmapadam. Okay, karmapadam janaihi Janaihi will be kartrapadam. If you want to take, you can take janaihi as kartrapadam, adhyahritam you can. kartrapadam adhyahritam. Janaihi kartrapadam adhyahritam. Karma is chitadihi munihi. Munihi. Uchite is kriya. Passive is kriya. Karmani. Okay. Muni karmapadam and sthitadhihi will be vidheya visheshana to muni. Atuvanti manishini sthitadhihi antaru. Okay. Okay, thank you, madam. Astu. Anantaram Allirani Bhagini patitum ichchati va? भगिनि यः सर्वत्र न हि स्नेहस्तत्ता प्राप्य सर्वत्र नभिस्नेहस्तत्ता प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता सर्वत्रान् अभिस्नेहः तत्तत् प्राप्य शुभाशुभं यः सर्वत्र अभिस्नेहः तत् प्राप्य शुभाशुभं न अभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता अभिनन्दति अभिनन्दति पदपरिचय यद् शब्दः दकारान्तः सर्वनाम पुल्लिङ्ग प्रथमा एकवचनं
सर्वत्र अव्ययम् अभिस्नेहः अकारान्त पुल्लिंग प्रथमा एकवचनं तत् तद् दकारान्त सर्वनाम नपुंसकलिंग प्रथमा एकवचनं प्राप्य लघन्तम् अव्ययम् शुभाशुभम् अकारान्त नपुंसकलिंग द्वितीय एकवचनम् अभिनन्दति अभि नदी परस्मैपदी कर्तरी लट्लकारं पदपुरुष एकवचनम् अभिनदी రెండు ఉన్నాయన్నమాట. దేష్టి ద్విష్టి పరస్మైపది కర్తరి లట్ట ప్రథమ పురుష ఏకవచనం తస్య తద్ దకారాంత సర్వనామ పుంలింగ షష్ఠి ఏకవచనం పరిజ్ఞా ఆకారాంత స్త్రీలింగ ప్రథమ ఏకవచనం ప్రతిష్ఠిత ఆకారాంత స్త్రీలింగ ప్రథమ ఏకవచనం పదార్థः యః యః పురుషः సర్వత్ర సర్వదా అభిస్నేహः అనురాగः अनभिस्नेहः अनुरागः अननुरागः अनभिस्नेहः अननुरागः तत्तत् शुभाशुभं साधु असाधु वा प्राप्य लब्ध्वा न अभिनन्दति न प्रहृष्यति न द्वेष्टि न कलहायते तस्य तादृश्य प्रज्ञा बुद्धि प्रतिष्ठिता अतिस्थिरा यह सर्वत्र अन्वयः यह सर्वत्र अनभिस्नेहः तत्तत् शुभाशुभं प्राप्य न अभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता भवति आकांक्षा न अभिनन्दति न द्वेष्टि किं कृत्वा न अभिनन्दति न द्वेष्टि प्राप्य न अभिनन्दति न द्वेष्टि किं प्राप्य न अभिनन्दति न द्वेष्टि शुभाशुभं प्राप्य न अभिनन्दति न द्वेष्टि किं शुभाशुभं प्राप्य न अभिनन्दति न द्वेष्टि तत्तत् शुभाशुभं प्राप्य न अभिनन्दति न द्वेष्टि कः तत्तत् शुभाशुभं प्राप्य न अभिनन्दति न द्वेष्टि अनभिस्नेहः तत्तत् शुभाशुभं प्राप्य न अभिनन्दति न द्वेष्टि कुत्र अनभिस्नेहः तत्तत् शुभाशुभं प्राप्य न अभिनन्दति न द्वेष्टि सर्वत्र अनभिस्नेहः तत्तत् शुभाशुभं प्राप्य न अभिनन्दति न द्वेष्टि यः सर्वत्र अनभिस्नेहः तत्तत् शुभाशुभं प्राप्य न अभिनन्दति न द्वेष्टि तस्य किं भवति यः सर्वत्र अनभिस्नेहः तत्तत् शुभाशुभं प्राप्य न अभिनन्दति न द्वेष्टि तस्य प्रज्ञा भवति यः सर्वत्र अनभिस्नेहः तत्तत् शुभाशुभं प्राप्य न अभिनन्दति न द्वेष्टि तस्य प्रज्ञा कथं भूता भवति यः सर्वज्ञ अनभिस्नेहः तत्तत् शुभाशुभं प्राप्य न अभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता भवति तात्पर्यं स्थितप्रज्ञः देह जीवितादिषु सर्वत्र स्नेहरहितः भवति सः शुभं प्राप्य न अभिनन्दति अशुभं प्राप्य न द्वेष्टि शुभाशुभयोः विषये सः निर्लिप्तः भवति व्याकरणं सन्धिः सर्वत्रानभिस्नेहः सर्वत्र अनभिस्नेहः सवर्णदीर्घसन्धिः अनभिस्नेहः तत् विसर्गसन्धिः सकारः नाभिनन्दति न अभिनन्दति सर्वणदीर्घसन्धिः समासः अनभिस्नेहः न विद्यते अभिस्नेहः यस्य सः नैव हुरिः शुभाशुभं शुभं च अशुभं च अनयोः समाहारः द्वन्द्वः कृदन्तः प्राप्य प्र आप लेप् प्रतिष्ठिता प्रतिष्ठा ता कर्तरि प्रत्ययात् स्था धातु प्रति उपसर्ग अत्र क्रियापदानि कानि अभिनन्दति न द्वेष्टि न अभिनन्दति अभिनन्दति द्वेष्टि न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता भवति भवति अपि अध्याहर्तं स्वीकरणीयं सो अत्र
Yaha na dveshti. Yaha shubhashubham prapya na abhinandati. Anabhisnehaha. So let us look at the anvaya. Yaha sarvatra anabhisnehaha tattat shubhashubham prapya na abhinandati. So atra abhinandati kriyapadam asti. Tat atra kartrupadam kim? Anabhisnehaha. Anabhisnehaha. Yaha anabhisnehaha na abhinandati. Kim kritva na abhinandati? Shubhashubham Prapya na abhinandati. So kriyapadam na abhinandati. Kartrupadam anabhisneha. Yaha na abhinandati. So here yaha na abhinandati. Saha tasya prajna pratishtita bhavati. So let us keep it simple first. Yaha na abhinandati tasya prajna pratishtita bhavati. Okay. So here yaha will be the kartrupadam of abhinandati. Na abhinandati. Yaha na abhinandati. Yaha abhisneha anabhisneha prapya na abhinandati. Did you get it? Yaha anabhisneha prapya. Yaha anabhisneha shubhashubham prapya na abhinandati. Tasya prajna pratishtita bhavati. So here for the prapya, anabhisneha shubhashubham prapya. So I'm trying to see anabhisneha. Yaha anabhisneha shubhashubham prapya abhinandati. Na abhinandati. Na abhinandati. Na tasya prajna pratishtita bhavati. So here we can take yaha as visheshana to anabhisneha. Yaha anabhisneha shubhashubham prapya na abhinandati. Tasya prajna pratishtita bhavati. So here yaha and tasya are the connecting points. Not like we discussed many times. Yaha saha in the yat and tat shabda, the vibhaktis can be different in both. Here yaha is in prathama vibhakti. In the second part, tasya is in shashti vibhakti, which is fine. Okay. Yaha aham pashyami tasya nama ramaha. Yaha balakaha aham pashyami tasya nama ramaha. Like that. Okay. So yaha balakaha, the boy that I saw, his name is Sambandha. So here yaha and tasya will be linked. So yaha anabhisnehaha shubhashubham prapya na abhinandati tasya prajna pratishtita bhavati. Okay. And also there is another connection. Yaha na dveshti tasya prajna pratishtita bhavati. That also is there. These two are so na abhinandati na dveshti. Those two kriya padani again we can join. So these are two things that are done. So yaha na abhinandati na dveshti cha. Tasya prajna pratishtita bhavati. So that also we can join. Both the na dveshti and na abhinandati we can join. Tasya prajna pratishtita bhavati. So that is how the anvaya goes. Yaha sarvatra anabhisnehaha tattat shubhashubham prapya. So here tat shubhashubham. Here tat will be the visheshanam to shubhashubham. Okay. And the second tat, sometimes this application we see repetition of a word. It is called vipsa.
in the sambandha, in the relation names, it is called vipsa. Whenever there is a repetition, the first word is connected to the first tat is connected to the second tat with the name vipsa. The second tat is visheshana to shubhashubham. Okay? Shubhashubham. Okay. And then in the samasa we have anabhisnehaha. Na vidyate abhisnehaha yasya saha. So what is anuraga? Anuragam is abhisnehaha. Anabhisnehaha, not having the anuraga, means he who is not emotionally attached, even with shubham and ashubham. Kshamatam Bhagini. Ah. Vitsa is the repetition, and first word is the vitsa. So what is second word is called? Second word, whatever relation it has. Here the tat, the second tat is related to shubha shubham as visheshanam. Okay. So it is marked as visheshana. The first tat is connected to the second tat with the relation name vipsa. Oh, I got it. Thank you. Astu. So atra anabhisnehaha na vidyate abhisnehaha yasya saha. So he who has no anuraga. Shubha shubham. Atra shubha shubham napumsakalinga ekavachane asti. Ataha samahara dvandvaha. So shubham cha ashubham cha anayoho samaharaha. Anantaram kridanta prapya. Ap dhatu pra upasarga lyabanta pratishtita. Stha dhatu ktha pratyayam prati upasarga. Astu. Dhanyavadah bhagini. Anantaram Subbarao Mahodaya patitum ichchati va? Subbarao Mahodaya nasti. Sulochana bhagini? Amanya. व्याकरणमपि अभवत् खलु? Abhavat. 58 shloka pataniyam. आमामाम्. यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता. पदच्छेदः. यदा संहरते च अयं कूर्मः अङ्गानि इव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता. पदपरिचयः. संहरते सं योग हृङ् धातुः आत्मनेपदी धातुः आत्मनेपदी कर्तरि लट्लकारः प्रथमपुरुष एकवचनम्. अयं मकारान्त इदं शब्दः सर्वनाम शब्दः पुल्लिङ्गे प्रथमविभक्ति एकवचनं. कूर्मः अकारान्त पुल्लिङ्ग शब्दः प्रथमविभक्ति एकवचनम्. अंगानि अकारान्त नपुंसकलिंग शब्दः द्वितीया विभक्तौ बहुवचनम्. इव अव्ययम्. सर्वशः अव्ययम्. इन्द्रियाणि अकारान्त नपुंसकलिंग शब्दः द्वितीया विभक्तिः बहुवचनम्. इन्द्रियार्थेभ्यः अकारान्त पुल्लिंग शब्दः पंचमी विभक्तिः बहुवचनम्. पदार्थः. यदा च यस्मिन् समये अयम् एषः कूर्मः कच्छपः अंगानि इव अवयवान् इव सर्वशः सर्वथा इन्द्रियाणि नेत्रादीनि इन्द्रियार्थेभ्यः विषयेभ्यः संहरते प्रत्यावर्तयति तस्य पुरुषस्य प्रज्ञा बुद्धिः प्रतिष्ठिता अतिस्थिरा. अन्वयमपि पठामि. पठतु भगिनि. अन्वयः. यदा अयं कूर्मः अङ्गानि इव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः संहरते तस्य प्रज्ञा प्रतिष्ठिता भवति. आकांक्षा. संहरते. कः संहरते? अयं संहरते. अयं केभ्यः संहरते? अयं इन्द्रियार्थेभ्यः संहरते.
अयं कानि इन्द्रियार्थेभ्यः संहरते अयं इन्द्रियाणि इन्द्रियार्थेभ्यः संहरते अयं कथम इन्द्रियाणि इन्द्रियार्थेभ्यः संहरते अयं सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः संहरते अयं कानि इव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः संहरते अयं अंगानि इव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः संहरते अयं कः अंगानि इव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः संहरते मान्य अत्र कः किमर्थं कूर्मः षष्ठी खलु प्रश्नः कः किमर्थं कूर्मः षष्ठी न प्रथमा विभक्ति एकवचनमेव ओ किमर्थं प्रथमा विभक्तौ अस्ति अङ्गानि कूर्म तस्य अङ्गानि इव एव खलु अदि how we have to take is कूर्मः यदा अङ्गानि अस्तु अस्तु अवगतं यथा अङ्गानि संहरति तथा एव अस्माभिः एव अस्तु मन्ये इदानीम् अवगतम् अस्तु मन्ये PDF मध्ये पटसङ्ख्या का महोदय 135 अस्तु क्षम्यतां मन्ये तो PDF पुस्तकं नास्ति मम समीपे गृहे एव 135 अस्तु मन्ये यदा 135 मन्ये అంటే పుస్తకే 135 PDF मध्ये न जानामि क्षम्यतां मन्ये एतत् गतं पञ्च श्लोकसङ्ख्या का श्लोकसङ्ख्या 58 क्षम्यतां मन्ये PDF अस्तु मन्ये यदा अयं कूर्मः अङ्गानि इव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः संहरते यदा अयं कूर्मः अङ्गानि इव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः संहरते तदा किं भवति यदा अयं कूर्मः अङ्गानि इव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः संहरते तदा प्रज्ञा भवति यदा अयं कूर्मः अङ्गानि इव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः संहरते तदा प्रज्ञा कथं भूता भवति यदा अयं कूर्मः अङ्गानि इव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः संहरते तदा प्रज्ञा प्रतिष्ठिता भवति यदा अयं कूर्मः अङ्गानि इव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः संहरते तदा कस्य प्रज्ञा प्रतिष्ठिता यदा अयं कूर्मः अङ्गानि इव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः संहरते तदा तस्य प्रज्ञा प्रतिष्ठिता तात्पर्यमपि वा मन्ये पठतु भगिनि तात्पर्यम् इन्द्रियाणि सर्वदापि शब्दादिषु विषयेषु प्रवृत्तानि भवन्ति कूर्मः यथा भयात् स्वानि अङ्गानि संकोचयति तथा यदा अयं ज्ञाननिष्ठायां प्रवृत्तः जनः सर्वाणि इन्द्रियाणि शब्दादिभ्यः संकोचयति तदा तस्य प्रज्ञा प्रतिष्ठिता भवति स च स्थितप्रज्ञः भवति संधिः व्याकरणं संधिः चायं च योग अयं सवर्णदीर्घसन्धिः कूर्मोऽङ्गानि कूर्मः युक्तम् अङ्गानि विसर्गसन्धिः सकारः रेफः उकारः गुणः पूर्वरूपं च अङ्गानीव अङ्गानि युक्तम् इव सवर्णदीर्घसन्धिः इन्द्रियाणि इन्द्रियार्थेभ्यः इन्द्रियाणि युक्तम् इन्द्रियार्थेभ्यः सवर्णदीर्घसन्धिः इन्द्रियार्थेभ्यस्तस्य इन्द्रियार्थेभ्यः युक्तं तस्य विसर्गसन्धिः सकारः समासः इन्द्रियार्थेभ्यः इन्द्रियाणाम् अर्थाः तेभ्यः षष्ठी तत्पुरुषः समासः अस्तु भगिनि धन्यवादः क्रियापदं किम् प्रतिष्ठिता भवति इत्यर्थः प्रतिष्ठिता तत् एकं क्रियापदं द्वितीयं संहरते
Samharate. So kaha samharate? कः संहरते इत्युक्ते सर्वशः यः संहरते यदा अत्र कूर्मः अपि तस्य कर्तृपदं भवति वा मन्ये तत् अत्र कथं लेखनीयं यदा अयं here indicates यः इन्द्रियाणि संहरते सः इति वा अयम् इन्द्रियाणि संहरते कथं संहरते कूर्मः इव संहरते कूर्मः इव ayam indriyani samharate, or here in the place of ayam if we put yaha, actually it will be more easy to follow. More easy to follow, but it's okay since ayam is given. So ayam indriyani samharate, ayam indriyani katham samharate, kūrmaha iva samharate. Kūrmaha sarvashah angani katham samharate tatha iva ayam इन्द्रियार्थेभ्यः इन्द्रियाणि संहरते तदा तस्य प्रज्ञा प्रतिष्ठिता भवति. अत्र श्लोके पुनः यदा तदा अस्ति, अतः तदपि उपयोगं करणीयं. सो यदा एव दत्तमस्ति, तदा न दत्तमस्ति. सो तदा अध्याहृतं स्वीकरणीयं. यदा अयम् इन्द्रियार्थेभ्यः इन्द्रियाणि संहरते तदा तस्य प्रज्ञा प्रतिष्ठिता भवति. किन्तु अयं कथम् इन्द्रियाणि संहरते, कूर्मः इव यदा इन्द्रियाणि संहरते तदा तस्य प्रज्ञा प्रतिष्ठिता भवति. So for samharate the kartrupadam is ayam. अस्तु महोदय. कर्मपदं इन्द्रियाणि इन्द्रियार्थेभ्यः अत्र पञ्चमी भवति खलु. पञ्चमी विभक्तौ अस्ति, अपादानमस्ति, अपादानकारकमस्ति. अनन्तरं कूर्मः अङ्गानि सर्वशः, कूर्मः अङ्गानि सर्वशः, what it is doing is not given. We can take samharate again. Astu. Okay, but here samharate, what is samharate exactly? In what sense it is used? Pratyavartayati. Yeah, we can use samharate or sthapayati also you can take. Yatha kurmaha angani sthapayati. Like how it leaves. Until what does the tortoise do when there is a danger? It will act as though it is dead. How does it act as though it is dead? By letting go of everything. Even when the other animals try to roll it and do whatever it is, it will let loose. It will let go. As though it is a rock. It is dead. So yatha kurmaha angani sarvashah sthapayati, or samharate also we can use, but samharate is a stronger word to use with kurmaha, so sthapayati. अत्र संकोचयति इत्यपि दत्तमस्ति अत्र संकोचयति तथा और तदा तस्य प्रज्ञा प्रतिष्ठिता भवति. So for here sthapayati or sankochayati we can take as adhyahritam. So kurmaha will be the kartrupadam of that sankochayati. So kurmaha sankochayati. Kurmaha kam sankochayati, angani sankochayati. Katham sankochayati, sarvashah. Here sarvashah is from everything. Sarvashah, sarvatha means by all means, in all ways. So it is a kriya visheshana. Here sarvashah is taken in the sense of sarvatha, means in all means, by all means, in all ways. So how is it behaving with the angani? Like in all
in all means. By all means, it is just letting go. Anni vidhaluga. In Telugu, we can say anni vidhaluga. Udilesindi. Angani. So, in that sense, sarvashaha will become kriya visheshanam. Astu? So, iva api asti va shloke iva api asti. Astu. Any questions? Indriyarthebhyah, indriyanam arthaha tebhyah. So this is indriyanam arthaha. So shashti tatpurusha. Tebhyah is panchami vibhakti. The word, the samasa word itself is in panchami vibhakti, but it is shashti tatpurusha. So this, you have several sentences, and how you connect. Just go over this shloka several times, because some words are not given and the comparison is made with iva. So all that, practice a few times, so you will get that, the understanding of the Anvaya better. Yada ayam kurmaha. See here, ayam kurmaha is given. So there is a possibility for us to think that ayam is visheshana of kurmaha. But no. So like I said, there is more meaning than words. So we have to provide necessary words to make that meaning more explicit. Yatha kurmaha angani sarvashaha sankochayati, तथा अयम् इन्द्रियार्थेभ्यः इन्द्रियाणि संहरते, तस्य प्रज्ञा प्रतिष्ठिता भवति. अस्तु. Any questions? Okay. No chet, we shall stop here and continue next week. Astu. Shanti mantram. सुखिनः सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांतिः. धन्यवाद भगिनी. नमस्कारः. धन्यवादः भगिनी. सर्वेभ्यः